पवित्रो वातरागतो विवायमरे पुण्डरीकाक्षं दलायाभ्यन्तरचेयो पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनाद पुण्डरीकाक्षः ॐ पृथिवे ते मन्त्रस्य मेरुपृष्ठार्थे सुतलं छन्दः कुर्मो देवताः तन्पवित्रकर्णे विनियोगः ओम पृथ्वी त्वयाधिका लोका देवीर्वां विष्णुनाधिता त्वं च धारय मां देवे पवित्रं कुरुचातना चतुरोऽप्यणि महामाये दिव्यतेजातमन्विते विदखामध्ये तेजो हृद्यं करस्व मे ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः वसुदेवसुतमदेवं कंसचारूढमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् ॐ साम्बं गणपतिं नत्वा विश्वेशं माधवं तथा गुरुज्ञानमृतं चैव मातरं पितरं तथा यस्य माता उमादेवी पिता यस्य च शङ्करः मूषकः वाहनं यस्य सः मां पातु गजाननः ओम पिता धर्मा पिता कर्मा पिता हि परमो तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः ओम तीक्ष्णदंष्ट्र महाकाय कल्पान्तर्जहनोपमा भैरवाय नमस्तव्यं मनुष्यां दातुमर्हते ओम मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये हस्ते पुष्पाक्षतान् गृहीत्वा भगवान श्री गणेश जी के सहित समस्त देवी देवताओं का तथा अपने माता पिता के सहित समस्त पितरों का ध्यान करें, सभी तीर्थों का सभी देवों का ध्यान करिए और अपने कल्याणार्थ निवेदन करिए। हरि ओम आनो भद्राः व्रतभोजन्तु विषवतो दपदासो अभरेतादभेदः देवानो जनादमितवृधे आधानप्रायो रक्षितारो दिवे दिवे देवानां भद्रासमदर्जो यतां देवानागुमरातिरभिनो निवर्ततां देवानागुंसख्यमुपधे धीमाभ्वयं देवान आयुः प्रतिरन्तो जीवसेतान् भूर्भयानि विदाहो महे भयं भगमित्रमदिते दक्षमदरेदं वा अद्यभणं वरुणगोन्धो ममसविनाथर्तवतेनः सुभगामायत्करता तन्नो पातो मयो भुवातो भेखजन्तं माता पृथिवे तत्पिताद्यो तदग्रामाणः सोमसुतो मयो भुवस्तदशविना दृढतां तृष्णया युवां मातमे सान्यं जगतस्तस्तकल्पतेन्द्रियं जयभवते हो महे भयं मा पुखानो यदा वेदतां सकृते रक्षिता पायुरतं स्वस्तये स्वस्ति न इन्द्रो वृद्धद्रवा स्वस्ति नः पुखा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टाने मेः स्वस्ति नो बृहस्पतिर्दधातु बृहदर्वा मरुतः वृष्णिमातरः शोभाञ्जावानो विदधे कोजकमयः अग्निजिह्वा मानवः घोरजगजदो विश्वेन्नो देवा अवतागमन्निः भद्रं कर्णेभिः दृढयाम देवा भद्रं पश्येमाक्षाभिर्यजतराः युधिरैरङ्ग
इष्टदेवताभ्यो नमः ॐ कुलदेवताभ्यो नमः ॐ ग्रामदेवताभ्यो नमः ॐ स्थानदेवताभ्यो नमः ॐ वास्तुदेवताभ्यो नमः ॐ सर्वेभ्यो देवेभ्यो नमः ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ धैर्यबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ॐ विश्वेशमाधवं दण्डं दण्डपाणिं च भैरवा वन्दे काशीं गुहां गङ्गा भवानीं मणिकर्णिका वक्रतुण्ड महाकाय कोटिसूर्या समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा त्वक्कश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नः तस्य न जायते शुक्लां वरदं देवां जटिवर्णां चतुर्भुजां प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अव्यर्थजातधिर्यर्थं भोजताय दुरादुरैः सर्वविघ्नहरतमय गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सर्वदा सर्वकार्येषु नास्ति मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनं हरेः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते त्रिविक्रमस्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्द्रियवरव्यामो दयर्थो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः कथराजरविजयोर्भोजरधवानेधर्मधर्ममा अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां दिव्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मृतः सकलकल्याणभाजनं यत्र जायते पुरुषोत्तमं नित्यं भजामि शरणं हरेः सर्वे द्वारम्भकारेषु त्रयस्त्रिभुवनेश्वराः देवादिशन्तु सिद्ध्यब्राह्मेशान जनार्दनाः विनायकं गुरुं भानुं ब्रह्म विष्णुमहेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये अयोध्या मथुरा माया काले काञ्चयवन्तिका पुरे द्वारावती चैव सप्तैतामोक्षदायिकाः त्रिवेणीं माधवं सोमं भरद्वाजं च वासुदेवं वन्दे अक्षयवटं शेषं प्रयागं तीर्थनायकां श्रीमन्मङ्गलमूर्तये नमः अयमारम्भः श्रीमाय भवतु।